श्रीगुरुभ्यो नमः। कक्षायाः आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरा नतोऽस्मि। ह्यः एकः तत्र प्रश्नः पृष्टः आसीत् ग्रूप् मध्ये। श्रूयते खलु मम ध्वनिः? आं महोदय। तत्र प्रथमः प्रश्नः आसीत् अकारः किमर्थः इति चेत् तत्र तस्य किमपि प्रयोजनं नास्ति, तत्तु केवलम् उच्चारणार्थं तावदेव वर्तते। तद् किं कृतावै च इत्यत्र इदुतौ इति यः तत्र तकारः इत् उत् इति तकारः यः पठितः वर्तते, तस्य तकारस्य किमपि प्रयोजनं नास्ति। तत्र तप्रकरणं किमर्थं कृतम् इति प्रश्नः आसीत्। नाम तकारः किमर्थः इति चेत् तद् उच्चारणार्थः केवलं, तस्य किमपि विशेषणप्रयोजनं नास्ति। ज्ञातं वा? हरि ओम्। ज्ञातं खलु? वस्तुतः मया न श्रुतं, भवता किम् उक्तं न मया श्रुतं न वा? श्रुतम्। अधुना श्रूयते खलु? न श्रूयते, अधुना श्रूयते, अधुना श्रूयते। तत्र घृतावै च इदुतौ इति सूत्रे तकारग्रहणं किमर्थं कृतम् इति भवतां प्रथमः प्रश्नः आसीत्। तत्र तकारग्रहणं किमर्थम् इत्युक्ते तस्य उच्चारणार्थत्वं केवलं स्वीक्रियते, तत्र विशेषेण किमपि प्रयोजनं नास्ति तस्य। स्पष्टम्। अस्तु वा। द्वितीयः प्रश्नः कः आसीत् इत्युक्ते गौरवरूपः दोषः किमर्थम् इति खलु? सत्यं सत्यं। पश्यन्तु, तत्र ग्रहणवादिन् पक्षे किं प्लुतावै च इदुतौ इति यत् सूत्रमस्ति तद् न अपेक्षितम्, परन्तु अग्रहणवादिपक्षे अपेक्षितम्। तर्हि ग्रहणवादिपक्षे सूत्रं न अपेक्षितम् इति लाघवं जातम्, अग्रहणवादिपक्षे सूत्रम् अपेक्षितम् इति तु गौरवम्। तदेकं सूत्रम् अधिकं स्वीकर्तव्यं खलु। अतः तेषां मते गौरवरूपः दोषः। सम्यक् वा? ग्रहणवादिनां पक्षे गौरवरूपः दोषः। अग्रहणवादिनां पक्षे, ग्रहणवादिनां पक्षे नास्ति। यतः ग्रहणवादिनां तु न अपेक्षितं खलु सूत्रं। तैः तु गुरुर्नृतो इत्यनेनैव सूत्रेण साध्यते, परन्तु अग्रहणवादिपक्षे सूत्रं स्वीकर्तव्यं भवति इत्यतः अग्रहणपक्षे गौरवरूपः दोषः स्यात्। अग्रहणवादिपक्षे सूत्रम् अपेक्षते सत्यम् इति कृत्वा तत्र दोषः, तत्रापि दोषः वक्तव्यम्। कुत्र? अग्रहणवादिनां पक्षे। अग्रहणपक्षे एव दोषः, ग्रहणपक्षे नास्ति दोषः। अग्रहणपक्षे एव गौरवरूपः दोषः कस्मिन् पक्षे इति चेत् अग्रहणपक्षे एव। यतः ग्रहणपक्षे सूत्रं न वक्तव्यम् इति लाघवमस्ति, परन्तु अग्रहणपक्षे तु सूत्रं स्वीकर्तव्यम्, अतः तद् गौरवम्। ज्ञातं वा? मध्ये मध्ये न श्रूयते। प्रायः भवताम् इंटरनेट् समस्या अस्ति वा इति। श्रूयते खलु? अन्येषां कृते मम ध्वनिः श्रूयमाणः वा? आम् आचार्य, श्रूयते। नमस्कारः आचार्य। भवतां कृते अवगतं वा इदानीं? आमाम् अवगतम्। तृतीयः प्रश्नः कः इति मया न गृहीतः।
हा न कृपया तृतीयः प्रश्नः कः इति पश्यतु, अनन्तरं पृच्छामि। हा। एकवारं तृतीयं प्रश्नं वदन्ति वा? प्रायः तेषां कृते न श्रूयते वा इति। हा, भवती पृच्छन्तु भगिनि। आचार्य, अग्रहणपक्षे अत्र अग्रहणपक्षे अवयव स्वीकृतः अस्ति इति अनेन सूत्रेण ज्ञायते। हा? सूत्रेण अवयवस्य ग्रहणपक्षे क्षम्यताम्, अग्रहणपक्षे अग्रहणपक्षमास्तु, केवल सूत्रेण ज्ञायते यत् अत्र अवयव यः ऐकार औकार मध्ये यः इकार उकारः अस्ति तस्य प्लुत भवति सम्यक् इति अवयवं स्वीकृत्य एतत् सूत्रस्य निर्माणम् अस्ति। तर्हि अनेन अवयवं हा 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 वदन्तु वदन्तु हा न वदन्तु। वदतु कृपया आचार्य। न, प्रश्नं पूर्णं कुर्वन्तु, क्लेशो हा, नास्ति। तर्हि अत्र अनेन न ज्ञायते वा यत् ग्रहणपक्षं न स्वीकृतमस्ति सूत्रकारेण? ग्रहणपक्षं स्वीकृतमस्ति चेत् पुनः अवयवस्य ग्रहणं करोतु इति नैव, सूत्रं किमर्थं पश्यन्तु वदति? पश्यन्तु, ग्रहणपक्षेऽपि इदं सूत्रम् अपेक्षितमेव इति खलु, साधितं खलु अस्माभिः अग्रे पुनः। आम्, किन्तु ग्रहणपक्षे साधितं, चिन्ता नास्ति, किन्तु अग्रहणपक्षे एव अत्र गौरवमिति उक्तमस्ति खलु। सत्यं। तर्हि तत्तु तैः गौरवं किम् आदाय तस्य पश्यन्तु निवारणार्थं वयं हा पश्यन्तु तत्तु किमर्थम् उक्तमासीत् इत्युक्ते तैः किं चिन्तितं नाम, ग्रहणपक्षे सूत्रं न अपेक्षितम् अतः गौरवमिति उक्तम्। हम्म परन्तु अग्रे हम्म साधितं खलु पुनः। किं आं साधितं हा आं साधितमस्ति, किन्तु तत्र उदात्तस्य अपि उदात्त इति एक अधिकार तत्र एतत् सूत्रे हम्म, प्लुता वैच्च इदुतौ अत्र एकम् हम्म। अधिकारः अपि आयाति खलु, प्लुतः तथा च उदात्त किमपि अस्ति खलु आचार्य, तस्यापि अधिकारः तत्र आयाति। तर्हि अकारस्य उदात्तत्वं भवेत्, इकारस्य प्लुत भवेत् इति विचारः अस्ति वा अत्र? तेन अत्र अवयवः स्वीकृतमस्ति वा, अवयवः स्वीकृतः अस्ति वा सूत्रे? तत्र अधिकारः अस्ति इति वा? नास्ति आमाम्, खलु। अस्ति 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 अस्ति, एकवारं पश्यतु आचार्य, अनुवृत्तिसहितसूत्रं पश्यतु आचार्य। प्लुता वैच्च इदुतौ इत्यत्र। एकं क्षणम्। हा हा आम्, पूर्वत्र सिद्ध्यं पदस्य तथा च वाक्यस्य टेः प्लुतः उदात्तः। उदात्तः इति किमस्ति आचार्य, तत् न अवगतम्। वाक्यस्य टेः प्लुतः उदात्तः, तर्हि अत्र स्वरप्रकरणस्य किमपि अस्ति वा सम्बन्धः? तेन अत्र अवयव स्वीकृतमस्ति, अवयवः स्वीकृतः अस्ति इति मन्ये अहम्। अन्यथा न न ग्रहणपक्षे न अग्रहण हा? न न तथा अन्यथा अवयवग्रहणमिति किमपि नास्ति तत्र। अन्यथा दूराद्दूते अहं तस्मिन् दिने आचार्य प्रश्नं पृष्टवती खलु एकं सूत्रं, तर्हि दूराद्दूते च इति सूत्रम्, आम्, हा तत् तेन अनेन सूत्रेण तेन सूत्रेण अपि ऐकार औकारस्य प्लुत भवति। हा, तर्हि सत्यं, तेन तत्र तु तेन किम् हम्म उच्यते इत्युक्ते ऐचः प्लुतः खलु, अत्र तु तद् अवयवभूतयोः प्लुतः उच्यमानः अस्ति। हम्म आम् ऐचः आचार्य, प्लुतः न तत्र तद् एक अवयवयोः सूक्ष्मभेद, प्लुतः। हा तर्हि परसूत्रमस्ति यत् गुरोर्नृतः इति परसूत्रमस्ति, दूराद्दूते पूर्वसूत्रम्, अनन्तरं हा प्लुतावैच्च इदुतौ इति इतोपि परसूत्रं। तर्हि सत्यं प्रथमसूत्रमस्ति दूराद्दूते च, सत्यं। द्वितीयसूत्रमस्ति गुरोर्नृत, अनन्तरं हा तृतीयं सूत्रमस्ति प्लुतावैच्च इदुतौ। आम्, तर्हि सत्यं। प्रथमे सूत्रे उक्तमस्ति अकार इकारस्थ यः क्षम्यताम्, एकार ओकारस्थ यः ऐकार औकार यः अवयवभूत यः इकार उकारः अस्ति तस्य प्लुत भवति। गुरोर्नृतः हम्म इत्यनेन उक्तमस्ति यः ऐकारः अस्ति तस्य प्लुत प्राप्तः अस्ति।
तस्य टेः प्लुत हा तर्हि तृतीयसूत्रेण पुनः अवयवः स्वीकृतः अस्ति इति सर्वं कथं सङ्गच्छति एकवारं वदति किम् पश्यन्तु, तृतीयं सूत्रेण दूराद्धूते पुनः च इत्यनेन सूत्रेण तु केवलं सम्बोधनविषये तावदेव उच्यते। आम् दूराद्धूते इत्यनेन दूरात् सम्बोधनं कर्तुं यद् वाक्यम् अस्माभिः उच्चार्यते तस्य टी संज्ञकस्य प्लुतः पुनश्च उदात्तः च विधीयते। आम् सम्यक् वा? द्वितीयं आम् सूत्रं किमस्ति? गुरोरनृतो इति सूत्रम्। पुरोगतः हा तेन सूत्रेण किम् उच्यते इत्युक्ते यस्य शब्दस्य टिसंज्ञकस्य पूर्वसूत्रैः प्लुतः प्लुतत्वं पुनश्च उदात्तत्वम् उक्तम् इत्युक्ते दूराद्धूते च इत्यनेन सूत्रेण। आम् सम्यक् वा? तस्मिन् शब्दे विद्यमानाः ये गुरुसंज्ञकाः वर्णाः भवन्ति, ऋकारभिन्नाः। सम्यक् वा? आम् आम् तादृशवाक्ये ऋकारभिन्नाः ये अन्ये गुरुसंज्ञकाः वर्णाः भवन्ति। वर्णाः इत्युक्ते स्वरवर्णाः। सम्यक् वा? आम् आचार्य शृणोमि तेषां किं भवति? प्लुताः पुनश्च उदात्तः विधीयते आम् इति भेदः अस्ति अत्र। आम् तथैव अस्ति मम अपि शङ्का कः क्लेशः? न क्लेशः इति न यतोहि अन्ते यदि अष्टमाध्यायस्य द्वितीयपादस्य 106 अस्ति खलु तर्हि आल्मोस्ट् अन्तिमसूत्रम् इति वक्तुं शक्नुमः 108 पर्यन्तं सूत्राणि सन्ति तत्र द्वितीयपादे 106 सूत्रम् अन्ते तर्हि अस्य सूत्रस्य आवश्यकता किमस्ति यत् यतोहि पूर्वेण सूत्रेण एव सर्वं कार्यं भवति तर्हि पूर्वेण सूत्रेण न प्राप्तं खलु पूर्वेण सूत्रेण कार्यम्। अग्रहणपक्षे ग्रहणपक्षे इति अस्ति खलु किन्तु अत्र तु दृश्यते आचार्ये यद् ग्रहणपक्षः अपि अत्रापि गुरोर्नृतः तथा च दुराद्धूते इत्यनेन ज्ञायते खलु आचार्ये यत् तत्र किमस्ति अवयवग्रहणं कृतमस्ति। तदेव मम स एव प्रश्नः। अत्र अवयवग्रहणं वा न वा इति चिन्तनमेव नास्ति खलु सूत्रकथनवेलायां तु। अवयवम् आदाय तत् किमपि कार्यं न क्रियमाणं खलु। सत्यं चिन्तनं कर्तव्यमस्ति। तत्र अवयवाः गृह्यन्ते वा न वा इति आदाय कथं वक्तुं शक्नुमः इदं सूत्रम् अपेक्षितं वा न वा इति? तथैव अस्ति प्रश्नः। न शक्यते वक्तुम् इत्येव। अवयवाः गृह्यन्ते वा न वा तद्वयेपि सूत्रम् अवश्यं वक्तव्यमेव। तर्हि सूत्रस्य आवश्यकता कार्यं साधयितुं नैव शक्यते। तर्हि सूत्रस्य आवश्यकता अस्ति एव। आम् अवश्यम्। तर्हि सूत्रकारेण पक्षद्वयमपि स्वीकृतमस्ति इति मन्तव्यं वा? वस्तुतः सिद्धान्तितः पक्षः तु एकः एव अस्ति, परन्तु सूत्रं तु पक्षद्वयेपि इत्युक्ते ग्रहणपक्षेपि अपेक्षितमेव भवति इत्येव अन्ततो गत्वा आशयः। ग्रहणपक्षे तु अवश्यं वक्तव्यमेव भवति। तेषाम् आशयः आसीत् ग्रहणपक्षे न अपेक्षितमिति, परन्तु ग्रहणपक्षेपि अपेक्षितमिति साधितम् अन्ततो गत्वा। अस्तु आचार्य। स्वतः सिद्धान्तितः पक्षः तु ग्रहणपक्षः एव। सिद्धान्तितः पक्षः कः? अग्रहणपक्षः। ग्रहणपक्षः, अग्रहण न। सिद्धान्तित आम् तर्हि ग्रहण एव तथैव तु सूत्रकारेण एव ग्रहणपक्ष इदानीम् अत्र स्वीकृतः अस्ति खलु इति मम अपि तर्हि सिद्धान्तपक्षः यः अस्ति सः एव इत्युक्ते सूत्रे यः अस्ति सः एव सिद्धान्तपक्षः। कस्मिन् सूत्रे? अस्मिन् सूत्रे प्लुतावैच इद्युतौ इत्यत्र अवयवग्रहणं कृतमस्ति। तस्मिन् सूत्रे अवयवग्रहणं कृतम् इति न वक्तव्यं। तत्र तु किम् उच्यते इत्युक्ते ऐचः यद् पूर्वसूत्रैः यत् कार्यं प्राप्तम् ऐच् वर्णानां तद् ऐच् वर्णानां न भवति, अपि तु तद् अवयवभूतानाम् इकार उकाराणां भवति इति तावदेव उच्यते तत्र तु। आम् आचार्ये तर्हि वस्तुतस्तु तु वयं वदामः चेत् पञ्च एव स्वराः अ इ उ ऋ ऋ। आम्
एते तु सन्ध्यक्षराणि। तर्हि अत्र यदा प्लुतसंज्ञा कस्यापि भवति तर्हि एतत् पञ्चस्वराणाम् एव प्लुतसंज्ञा भवति। मम चिन्तनम् एवं अहं किञ्चित् वदामि। तर्हि हम्म, पञ्चस्वराणाम् एव प्लुतसंज्ञा भवति। तर्हि इदानीम् ऐ अस्तु औ वा ओ औ किमपि आयाति तर्हि हम्म, तस्य साक्षात् प्लुतसंज्ञा कथं भवति? नैव भवति। कस्य कस्य ऐ औ इत्यस्य साक्षात् किमर्थं न भवति? प्लुतसंज्ञा कथं भवति? यतोहि स्वराणामेव अस्ति खलु प्लुतसंज्ञा। तर्हि ऐकारः स्वरवर्णः न वा? अस्ति किन्तु सन्ध्यक्षरम् अस्ति तर्हि खलु तत्र इ भवतु मिलित्वा अस्ति खलु। तर्हि भवतु तर्हि नाम तेन अस्ति सन्धिवर्णः वा अत्र? चेदपि भवान् पश्यन्तु सन्धिवर्णः चेदपि स्वरवर्णस्तु वर्तते खलु। आं वर्तते आचार्य, हा सत्यं तर्हि वर्तते अवश्यं एव। तस्य अवश्यम् अस्ति एव प्लुतसंज्ञा अस्ति, कुतः नास्ति? आम् इत्युक्ते तस्य स्वस्य प्लुतसंज्ञा इत्युक्ते यः ऐकारः अस्ति तत्र यः आम् ऐत्वमस्ति तस्य प्लुतसंज्ञा आम् नास्ति, अपि तु अकार इकारस्थ इकारः इति अस्ति। इति ते कुत्र उक्तम्? अहं मम चिन्तनम् अहं न कुत्र न उक्तं न तत् तथा जानामि। नास्ति तथा तथा नास्ति तथा नास्ति। नास्ति तर्हि इकारस्य नास्ति। एव भवति खलु इदानीम् अत्र, यतोहि तत्र अकारस्य प्लुतसंज्ञा न भवति इति उक्तमस्ति। कुत्र ऐकार उक्तं पश्यन्तु, अकारस्य पश्यन्तु, प्लुतसंज्ञा नास्ति इति कुत्रापि न उक्तम्। ऐकारस्य नाम सन्धिवर्णानां प्लुतः नास्ति इति कुत्रापि न उक्तम्। अवश्यमस्ति। हम्म। तर्हि पश्यन्तु, एवं यदि वदामः तर्हि एकारस्यापि न स्यात् खलु, एकारः अपि सन्धिवर्णः एव आं तर्हि अनेन सूत्रेणापि ज्ञायते खलु यत् साक्षात् ऐकारस्य प्लुत न भवेत् इति। इति नास्ति इति तु अत्र अस्मिन् न विवक्षितम्। गुरोर्नुत इति पश्यन्तु, सूत्रेण अत्र केवलं न विवक्षितमस्ति, अतः तथा उच्यते। केवलम् ऐच् वर्णानां विषये तावदेव। पश्यन्तु, तत्र अस्माभिः पूर्वं प्लुतावैच इदुतौ इत्यस्य प्रतिपः यदा पठितः तदा तत्र अस्माभिः एकम् उदाहरणं दृष्टं। देवदत्त एकारस्य प्लुतः तत्र अस्ति खलु। एकारस्य यः इकारः अस्ति तस्य अस्ति खलु प्लुत तत्। नास्ति, कुत्र उक्तम्? तर्हि एतत् गुरोर्नुत इति एकारस्य सूत्रेण प्लुतः वा? तत्र तु। हा तर्हि एवं। गुरोर्नुत इति सूत्रेण आम् आम्। तेन सत्यम्। अत्र एकारस्य प्लुत गुरोर्नुत इति सूत्रेण साक्षात् स्वीकृतमस्ति। तेन सत्यम्। अत्र तृतीयं सूत्रस्य आवश्यकता भवति इति मन्ये, यतोहि तत्र अवयवग्रहणमस्ति। गुरोर्नुत इत्यत्र अवयवग्रहणं नास्ति। तत्र तत्र तदवयवस्य न, तत्र साक्षात् ऐच् वर्णानाम् अथवा तु स्वरवर्णानामेव प्लुतः विधीयते साक्षात्। हम्म। अत्र किम् उच्यते इदानीम् अनेन सूत्रेण इत्युक्ते तत्र तदवयवानां भवति इति उच्यते। आम् तर्हि अवयवग्रहणं साक्षात् सूत्रकारेण अपि स्वीकृतमस्ति। किं किम्? सूत्रकारेण अपि अवयवग्रहणं स्वीकृतमस्ति। आं स्वीकृतम्। आम् अस्तु तर्हि सिद्धान्तपक्षः ग्रहणपक्षे वस्तुतः वक्तव्यं चेत् पश्यन्तु, ग्रहणपक्षे यदि अवयवाः एव गृह्यन्ते इति उच्यते, हा सत्यम्, अस्तु, ग्रहणम् एव भवति इत्येव वक्तव्यम्, विना साधयितुं न शक्यते। यदि प्लुतावेच इदुतौ हा, इति सूत्रेण तदवयवस्य नाम इकार उकारयोः कार्यम् इति न उच्यते तर्हि तत्र न ज्ञायते स्म। ऐच् वर्णानामेव प्लुतः स्यात्, परन्तु तत्र इष्टः तु वर्तते इकार उकारयोः प्लुतः, अतः विशेषेण पुनः पृथक् सूत्रं क्रियते। आम् आचार्य, सत्यं, धन्यवादः आचार्य, अवगतम् इदानीं, धन्यवादः। अन्येषां प्रश्नः अस्ति वा अथवा अग्रे गन्तुं शक्यते वा? अन्यः एकः प्रश्नः अस्ति तत्र हा। प्रतिपकारः ये वदन्ति क्रियते न्यासः एव इति अवश्यकर्तव्यतां दर्शयति। कृतपक्षे आम् अपि भागयोः विवृततरत्वात् प्रयत्नभेदात् इकार उकारयोः उकारभाग भाग उकाराभ्याम् अग्रहणात् अच् अभावात् तत्र सत्यं। तयोः अच् अभावः कथम्? पश्यन्तु, अस्त्वं तावत् माहेश्वरसूत्रे पठितानां वर्तते, सत्यं वा? नाम अच् प्रत्याहारे पठितानाम् एव अच्त्वम्। असत्यम्, अक्षरसमाम्नाये पठितानाम् अस्त्वम्। अरे अच् इति वदामः चेत् स्वराणामेव ग्रहणं, तेषां आं सत्यम्। स्वरत्वम् अस्ति आम्, परन्तु अच्त्वं नास्ति तावदेव। केषाम् अस्त्वं? पश्यन्तु,
ये अच्वर्णाः ते स्वरवर्णाः एव अवश्यं द्वयमपि अस्ति। तर्हि अनेन किम् तत्र उच्यमानमस्ति पश्यन्तु, अनेन प्रतिपकारस्य आशयः कः अस्ति इत्युक्ते ऐकारे विद्यमानः यः तस्य अच्त्वं नास्ति इति उच्यमानम्। किमर्थम् इत्युक्ते तत्र तर्हि तत्र विवृततरत्वमस्ति। सत्यम् हम्म, ऐकारे विद्यमानः यः इकारः हम्म। तस्य परत्वं तु अस्ति परन्तु अच्त्वं नास्ति। अतः एव तत् साधितं खलु इदानीं। तदर्थमेव सूत्रम् अपेक्षितम् इति उक्तं खलु। आम् आम् सत्यम्। अनेन सूत्रेण इदानीं साधितम्। अस्तु, वक्तुं शक्यते स्वरवर्णः तु वक्तव्यः एव, सः स्वरत्वम् अस्ति इत्यतः एव प्लुतः विधीयते, परन्तु तस्य अस्त्वं वक्तुं न शक्नुमः यतः प्रयत्नभेदः अस्ति इत्यतः। सम्यक् वा? प्रयत्नभेदात् अस्त्वं साधयितुं न शक्नुमः, परन्तु स्वरवर्णः तु सत्यं सः। अतः एव अच्त्वाभावादेव गुरोरनृतो इत्यनेन सूत्रेण साधयितुं न शक्नुमः इत्यतः एव इदं सूत्रम् अपेक्षितमेव ग्रहणपक्षेऽपि इति साधितम्। अवगतं वा? आम् आम् अवगतम्। अन्यः कोऽपि प्रश्नः अस्ति वा? अत्र न्यासः नाम किं? क्रियते न्यासः एव इति। न्यासः इत्युक्ते सूत्रकथनम् इत्यर्थः, सूत्रविवरणम् इति वा? अस्तु अवगतम्। व्याख्यानम् इति वा? तर्हि अग्रे गच्छामः अथवा प्रश्नाः आम्। सन्ति वा? अस्तु, तर्हि अस्माभिः तद्दिने अन्तिमः आक्षेपः अग्रहणपक्षे इतोपि एकं वार्तिकं विचार्यमाणमासीत्, तुल्यरूपे संयोगे द्विव्यञ्जनविधिः इति। यत्र तुल्यव्यञ्जनवर्णानां संयोगः वर्तते तत्र किं स्यात् इत्युक्ते व्यञ्जनद्वयम् आदाय किमपि कार्यं तत्र न स्यात् इति दोषः इति अस्माभिः चिन्तनं क्रियमाणम् आसीत्। यस्य मते तु ग्रहणं भवति तत्र तु वर्णद्वयं प्राप्यते, अतः क्लेशः नास्ति इति विचारः क्रियमाणः आसीत्। तत्र प्रदीपः वक्तव्यः अस्ति। तुल्यरूपः इति तुल्यरूप अवयवत्वात् संयोगः तुल्यरूपः, तस्य एकवर्णत्वं पूर्वपक्षे, सिद्धान्ते तु वर्णद्वयरूपता, आशु उच्चारणात् तु भ्रान्तमेकत्वज्ञानम् इति शिष्टसमाचारः इति तत्र लिख्यते। तुल्यरूपः संयोगः इति किमर्थम् उच्यते इत्युक्ते तुल्यरूप अवयवत्वात्। इदानीं कुक्कुटः इति अस्ति, ककारद्वयं तत्र पठितं, ककारद्वयस्य संयोगः वर्तते, तत्र व्यञ्जनद्वयस्यापि रूपं समानमस्ति। तर्हि तुल्यरूप अवयवत्वात् तत्र यः संयोगः अस्ति सः संयोगः अपि तुल्यरूपः इति कथ्यते। सम्यक् वा? तुल्यरूप अवयवत्वात् संयोगः तुल्यरूपः, समानं वर्णद्वयमपि अस्ति इत्यतः तत्र संयोगः यः वर्तते सः तुल्यरूपः संयोगः इति कथ्यते इत्यर्थः। तत्र यत्र संयोगः जातः तत्र तस्य एकवर्णत्वं पूर्वपक्षे, पूर्वपक्षे तस्य एकवर्णता स्वीक्रियते, अर्थात् कः पक्षः भवति? सः अग्रहणपक्षः। सम्यक्, अग्रहणपक्षे एकत्वं, सिद्धान्ते तु वर्णद्वयरूपता, ग्रहणपक्षे तु तत्र वर्णद्वयं वर्तते एव, यतः तदवयवः गृह्यते इत्यतः। स्पष्टं वा? तर्हि तत्र इदानीं यदा अस्माभिः कुक्कुट इति उच्चारणं क्रियते तदा तत्र एकः एव ककारः पठितः इति कदाचित् भाति। तत् किमर्थम् इति चेत् अस्माकम् उच्चारणम् अस्माभिः किं वेगेन उच्चारणं क्रियते इत्यतः तत्र एकत्वम् इति तु भ्रान्त्या प्रतीयते। वस्तुतः तत्र किमस्ति इत्युक्ते वर्णद्वयमेव वर्तते, परन्तु आशु उच्चारणात् तु भ्रान्तम् एकत्वज्ञानम् इति शिष्टसमाचारः इति अतः लिख्यते। शिष्टसमाचारः इत्युक्ते शिष्टानां व्यवहारः इत्यर्थः। अवगतम्? आम् अवगतम्। आचार्य एकवारं पुनश्च वदति किं शिष्टानां किम्?
शिष्टसमाचारः इति तत्र अन्ते लिखितं। शिष्टानां व्यवहारः कः वर्तते इत्युक्ते तत्र कदाचित् एकत्वमेव प्रतीयते खलु। कुक्कुट इत्यादिकं सर्वम् उच्चार्यते चेत् एकः एव ककारः तत्र वर्तते इति कदाचित् भ्रमः स्यात्। सः भ्रमः कुतः इति चेत् तत्र अस्माभिः वेगेन उच्चारणं क्रियते इत्यतः सः भ्रमः भवति इति शिष्टैः उच्यते इत्यर्थः। अस्तु, अवगतम्। तर्हि तत्र ग्रहणपक्षे तु किं ककारद्वयं पुनश्च पकारद्वयं तकारद्वयम् अस्ति इत्यतः तत्र संयोगसंज्ञा साधयितुं शक्नुमः। संयोगसंज्ञा वर्तते इति कृत्वा गुरुसंज्ञा सिद्ध्यति, गुरुत्वात् प्लुतः च सिद्ध्यति इति तत्र चिन्तनम् अस्माभिः कृतं पूर्वं। परन्तु अग्रहणपक्षे तद् न स्यात् इति खलु आक्षेपः कृतः आसीत्। इदानीं किं वदन्ति इत्युक्ते अग्रहणपक्षे अपि तत्र किं वर्तते, ककारद्वयं पकारद्वयं तकारद्वयं वर्तते एव इति साधयन्ति। तत् कथम् इति चेत् अग्रे लिख्यते, पश्यन्तु। यस्यापि न गृह्यन्ते तस्यापि द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ। अग्रहणपक्षेपि तत्र किमस्ति, ककारद्वयं पकारद्वयं तकारद्वयं वर्तते एव। तत् कथं ज्ञातुं शक्नुमः, ग्रहणं तु न भवति खलु इति चेत् तत्र उच्यते, पश्यन्तु। कुक्कुटः इति यदा उच्चार्यते तदा तत्र मात्राकालः ज्ञायते। कुक्कुट इति यदा अस्माभिः उच्चार्यते तदा तत्र मात्राकालः ज्ञायते। व्यञ्जनस्य कति मात्रा? अर्धमात्रा। अर्धमात्रा। सत्यं खलु? अर्धमात्रा। तर्हि अत्र तु आम्। मात्राकालः उच्यते। आम्। तत् कथम् इति चेत् तत्र मात्राकालः गम्यते इत्यतः एव अत्र किं वस्तुतः एकमात्रिकं व्यञ्जनं तु नास्ति कुत्रापि, सत्यं। तथापि अत्र मात्राकालः गम्यमानः इत्यतः ज्ञायते अत्र किमस्ति, वर्णद्वयं वर्तते इति ज्ञायते। अर्धर्धमात्रा वर्तते व्यञ्जनद्वयस्यापि, तर्हि एकमात्रा अत्र गम्यमाना इत्यतः अत्र वर्णद्वयमस्ति इति अवश्यं ज्ञायते अग्रहणपक्षे अपि। अतः तत्रापि क्लेशः नास्ति इति साध्यते। यस्यापि न गृह्यन्ते तस्यापि द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ। कथं, मात्रकालः अत्र गम्यते, कुक्कुटः इत्यत्र एकमात्रा गम्यते, सम्यक् वा? न च मात्रिकं व्यञ्जनमस्ति। मात्रिकम् एकमात्रिकं व्यञ्जनं तु कुत्रापि न उच्चारितं, सर्वत्रापि अर्धमात्रा एव व्यञ्जनवर्णस्य। अनुपदिष्टं सत् कथं शक्यं विज्ञातुम्? एकमात्रिकं व्यञ्जनं कुत्रापि न उपदिष्टम् इत्यतः तत् कथं वा ज्ञातुं शक्यते, अत्र वर्तते खलु। परन्तु सम्यक् वा इति चेत् तत्र एकमात्रिकं व्यञ्जनं नास्ति, अपि तु व्यञ्जनद्वयं वर्तते इति ज्ञायते। असत् च कथं शक्यं प्रतिपत्तुम्? असत् इत्युक्ते अविद्यमानं यत्, तत् कथं ज्ञातुं शक्यम् इत्यर्थः। ज्ञातं वा? आचार्य, अविद्यमानं कथं? विद्यमानम् अस्ति खलु ककारद्वयं। ककारद्वयं विद्यमानम्, एकमात्रिकं व्यञ्जनम् अविद्यमानं खलु। हा, एकमात्रिकं व्यञ्जनम्। तस्य अविद्यमानत्वं दर्शयति। हा, यदि वयं शीघ्रं वदामः चेत् तथा कथं ज्ञायते मात्राकालः अस्ति इति? तत्तु अस्माकम् उच्चारणदोषः। सः तु वयं वेगेन उच्चारयामः, अतः सः अस्माकं दोषः, परन्तु तत्र तु वर्तते। वयं तु जानीमः, परन्तु केन आधारेण अत्र उक्तमस्ति मात्राकालः वर्तते इति? उच्चारणमेव, उच्चारणमादाय एव मात्राकालः उच्यते। एवम्। अतः एव उक्तं खलु, भ्रान्त्या अस्मभ्यं कदाचित् तत्र भ्रमः भवति इति। वस्तुतः तु तत्र वर्णद्वयं। अन्तिमपङ्क्तेः कः अर्थः? असच्च कथं शक्यं प्रतिपादितुम्? असत् यद् अविद्यमानं तत् कथं वा ज्ञातुं शक्यते इत्यर्थः। कालस्य विषये उच्यते वा?
हा एकमात्रिकस्य व्यञ्जनस्य विषये उच्यते। आम्, एकमात्रिकं आम्, व्यञ्जनं न उपदिष्टमस्ति तर्हि तद् नास्ति, तस्य सत्त्वमेव नास्ति, तर्हि यद् असत् यद् अविद्यमानं तत् कथं वा ज्ञातुं शक्यते इत्यर्थः। आम्, अवगतं, धन्यवादः। तर्हि अग्रहणपक्षेऽपि अत्र वर्णद्वयमस्ति इति तु अवश्यं ज्ञायते एव इति उक्तम्। एतावत् स्पष्टं खलु? आम्। आम्, स्पष्टम्। आम् आचार्य। एतावत् भवतु। इतोपि अन्तिमं किञ्चिदेव शिष्टं। श्वः समाप्यते सूत्रम्। श्वः समापयामः। अनन्तरं किञ्चित् विरामं स्वीकुर्मः। स्पष्टम् अवलोकनं कुर्मः एकवारं। यद् न ज्ञायते तदग्रे स्पष्टं कृत्वा अनन्तरमेव अग्रिमं सूत्रं प्रति गच्छामः। सम्यक् वा? अत्र किं तर्हि कक्षा प्रष्टव्यमस्ति? भवति वा? श्वः तर्हि भवति। कक्षा आ? श्वः भवति। श्वः भवति। न न अनन्तरं चिन्तनं कर्तुं पुनश्च न न न नास्ति, स्वयमेव चिन्तनं कुर्वन्तु। यदि प्रश्नाः भवन्ति तर्हि प्रष्टुं शक्नुवन्ति। अस्तु आचार्य। श्वः एकं दिनं कक्ष्यां स्वीकरोमि, समापयामि। इदं सूत्रं श्वः समाप्यते। अनन्तरं स्वाध्यायं कर्तुं शक्नुमः। अस्तु वा? तर्हि अत्र समापयामः अद्य। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादः सर्वेभ्यः। धन्यवादः। धन्यवादः। धन्यवादः आचार्य। धन्यवादः। नमस्कारः आचार्य। शुभदिनं। प्रणामः। धन्यवादः।